Subscribe and share my channel Sudarsana. శ్రీ దత్తాత్రేయ శాంతి స్తోత్రము. నమస్తే భగవన్ దేవ దత్తాత్రేయ జగత్ప్రభో సర్వబాధా ప్రశమనం కురు శాంతిం ప్రయచ్చ మే అనసూయాసుత శ్రీసహ జనపాతకనాశన దిగంబర నమో నిత్యం तुभ्यं मे वरदो भव भूतप्रेतपिशाचाद्याः यस्य स्मरणमात्रतः दूरादेव पलायन्ते दत्तात्रेयं नमामितं यन्नामस्मरणाद्दैन्यं पापं तापं च नश्यति भीतिर्ग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामितं तद्रुस्फोटककुष्ठादि महामारी विशूचिकाः नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामितं सङ्गजादेशकालोत्स्थाः तापत्रयसमुत्थिताः श्यामं यत्स्मरणतो दत्तात्रेयं नमामितं सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामितं त्रिविधोत्पातशमनं विविधारिष्ठनाशनं यन्नामक्रूरभीतिघ्नं दत्तात्रेयं नमामितं वैर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् नश्यन्ति देहबाधाश्च दत्तात्रेयं नमामितं यच्छिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते यश्च मे सर्वतस्त्राता दत्तात्रेयं नमामितं जयलाभयसः कामा दातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदस्येमं पठेत्तत्प्रियो भवेत् देवनाथ गुरो स्वामिन् देशिकस्वात्मनायक त्राहि त्राहि कृपा सिन्धो पूर्णपारायणं कुरु इति श्रीमत्परमहंसपरिव्राजकाचार्यवर्य श्रीवासुदेवानन्द सरस्वती विरचितं श्री दत्तात्रेय शान्ति स्तोत्रं सम्पूर्णम्. Subscribe and share my channel Sudarsana.